नमः सर्वेभ्यः अस्माकं तर्कसङ्ग्रह इति वर्गे भवतां सर्वेषां स्वागतम्। अस्तु वंशी भगिनी पृच्छतु प्रश्नः कः? तत्र गिरां गुरुम् इत्युक्ते गिराम् इति कः अर्थः तत्र? गिरां गिर् गिरौ गिरः गिर् इत्युक्ते वाणी इति अर्थः। वाण्याः गुरुः शिवः। तादृश गिरां गुरुं विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य। समग्र विद्या के उपदेष्टा। So all the vidya has originated from him. तस्मात् एव सर्वाः विद्याः आविर्भूताः। तादृश गुरुं प्रणिपत्य। अस्तु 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 अवगतं भगिनि, धन्यवादः। अस्तु अग्रे गच्छामः वा? आम् आं भगिनि, कृपया। ओके, एतद् गतवर्गे कृतमस्ति। तर्हि इदानीं अग्रे पश्यामः। ओके, तर्हि ननु मङ्गलस्य कर्तव्यत्वे किं प्रमाणम् इति चेत् न शिष्टाचार अनुमितश्रुतिरेव प्रमाणत्वात् समाप्तिकामः मङ्गलम् आचरेत् इति श्रुतेः। तथा हि मङ्गलं वेदबोधिता कर्तव्यताकम् अलौकिक अविगीतशिष्टाचारविषयत्वात् दर्शादिवत् भोजनादौ व्यभिचारवारणाय अलौकिक इति, अत्र मुद्रणदोषः अस्ति, व्यभिचारवारणाय अलौकिक इति। रात्रिश्राद्धौ व्यभिचारवारणाय अविगीत इति, अत्रापि रात्रिश्राद्धौ इत्यत्र मुद्रणदोषः अस्ति। व्यभिचारवारणाय अविगीत इति। शिष्टपदं स्पष्टार्थं न कुर्यात् निष्फलं कर्म इति जडताडनादेः अपि निषिद्धत्वात् इति। तर्हि इदानीम् अत्र पूर्वपक्षी तत्र पूर्वं कुत्र स्थगितम् इति एकवारं पश्यामः। तर्हि तत्र चिकीर्षितस्य ग्रन्थस्य परिसमाप्त्यर्थं मङ्गलं विशिष्टाचार अनुमितश्रुतिबोधितकर्तव्यताकम् इष्टदेवता नमस्कारात्मकं मङ्गलं शिष्यशिक्षार्थं निर्विघ्नं चिकीर्षितं ग्रन्थादौ प्रतिजानीते इति प्रतिज्ञां करोति ग्रन्थकारः। किमर्थं मङ्गलं क्रियते इति? तर्हि पूर्वपक्षी पृच्छति, ननु मङ्गलस्य साधनत्वमेव नास्ति, मङ्गले कृते अपि कादम्बर्यादौ समाप्त्यर्दर्शनात्, मङ्गलाभावे अपि किरणावल्यादौ समाप्तिदर्शनात्, अन्वयव्यतिरेकव्यभिचारात् इति चेत् न। कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः, किरणावल्यादौ ग्रन्थात् बहिः एव मङ्गलं कृतम्, अतः न व्यभिचारः। तर्हि यदा ग्रन्थकारः प्रतिज्ञां करोति तदनन्तरं पूर्वपक्षिणः आक्षेपः, मङ्गलस्य समाप्तिसाधनत्वमेव नास्ति। किमर्थमिति चेत् तत्र व्यभिचारः अस्ति। कुत्रचित् मङ्गलं कृतं तथापि कार्यं समाप्तिः न साधिता, कुत्रचित् मङ्गलमेव न कृतं तत्र समाप्तिः साधिता इति कृत्वा कार्यकारणभावः अनयोः नास्ति इति आक्षेपं करोति। तदानीं तत्र समाधानं सिद्धान्तिभिः समाधानम् उक्तं यत् कादम्बर्यादौ मङ्गलं कृतं परन्तु यावत् अपेक्षितं तावत् न कृतम् इति कृत्वा समाप्तिः न लब्धा। किरणावल्यादौ ग्रन्थात् बहिः मङ्गलं कृतम् इति कृत्वा तत्र समाप्तिः अस्ति, अतः दोषः नास्ति इति समाप्यते पूर्वं। तर्हि इदानीं पुनः आक्षेपः अस्ति, ननु मङ्गलस्य कर्तव्यत्वे किं प्रमाणं? तत्र पूर्वपक्षी आक्षेपं करोति, मङ्गलम् इति वदति, तर्हि मङ्गलं कर्तव्यम् इत्यत्र किं प्रमाणम् अस्ति इति चेत् तत्र सिद्धान्ति वदति, तत्र शिष्टाचार अनुमितश्रुतिः एव प्रमाणं। स वदति, शिष्टैः मङ्गलस्य आचरणं कुर्वन्ति इति कृत्वा श्रुतेः अनुमानम् अस्ति। श्रुतौ अपि एवं, यद्यपि साक्षात् श्रुतौ तादृशवाक्यम् इदानीं न लभ्यते, पूर्वं प्रायः स्यात्, इदानीं न लभ्यते, परन्तु शिष्टैः आचर्यते। शिष्टैः एवमेव किमपि न क्रियते खलु, तत्र किमपि प्रमाणं भवेत् तर्हि श्रुतौ अपि एवं स्यात् इति अनुमीयते। श्रुतौ अपि प्रमाणम् अस्ति इति अनुमीयते। तर्हि कीदृश वाक्यं भवेत् श्रुतौ इति चेत्, समाप्तिकामः मङ्गलम् आचरेत् इति श्रुतेः, एतादृशवाक्यं श्रुतौ भवेत् इति अनुमीयते। तर्हि इदानीं तत्र
मङ्गलं कर्तव्यम् इति श्रुतौ अस्ति तर्हि श्रुतौ वेदबोधितकर्तव्यताकं साधनीयम्। अत्र अनुमानप्रयोगः अस्ति, मङ्गलं वेदबोधितकर्तव्यताकम् अलौकिक अविगीतशिष्टाचारविषयत्वात् दर्शादिवत्। तर्हि मङ्गलम् अस्ति अत्र पक्षः अलौकिक अविगीतशिष्टाचारविषयत्वम् इति हेतुः वेदबोधितकर्तव्यताकम् इति साध्यम्। तर्हि वेदबोधितकर्तव्यताकं मङ्गले साधनीयम्, मङ्गले साधनीयं। हेतुः अस्ति अलौकिक अविगीतशिष्टाचारविषयत्वं यथा दर्शादिवत् इति अस्ति। तर्हि अत्र अलौकिक अविगीतशिष्टाचारविषयत्वात् इत्यत्र अलौकिकम् इत्युक्ते लौकिकवस्तु नास्ति, इत्युक्ते वेदेन यत्किमपि उच्यते तत्तु लौकिकं नास्ति। लौकिकफलस्य प्राप्त्यर्थं वेदे किमपि न उच्यते, अलौकिकफलं प्राप्तव्यम् इति एव वेदस्य उद्देशः। तर्हि अलौकिकम् इति अत्र दत्तमस्ति। अविगीतम्, अविगीतं विगीतं नाम निषिद्धम्, अविगीतं नाम यद् निषिद्धं नास्ति। अलौकिकं यत्र अलौकिकत्वं वर्तते निषिद्धत्वं न वर्तते, शिष्टाचारविषयत्वं, शिष्टाचारः इत्युक्ते शिष्टः इत्युक्ते वेदेन यदुक्तं तस्य अनुसरणं यः करोति अथवा वेदेन यद् यदुक्तं तदनुगुणं क्रियां करोति तादृशः शिष्टः, शिष्टस्य आचारस्य विषयः अस्ति। इत्युक्ते अत्र यत्र यत्र अलौकिक अविगीतशिष्टाचारविषयत्वं वर्तते तत्र तत्र वेदबोधितकर्तव्यताकं वर्तते इति अस्माभिः साधनीयम्। तर्हि तत्र उदाहरणं दत्तमस्ति दर्शादिवत्। दर्शयागः इति कश्चन यागः अस्ति, वेदेन बोधितं वर्तते। दर्शयागे वेदबोधितकर्तव्यताकं वर्तते। दर्शयागः अलौकिकः, अलौकिकफलं प्राप्तुं स्वर्गं प्राप्तुं दर्शयागः क्रियते। अविगीतः अस्ति, निषिद्धं नास्ति, शिष्टाचारस्य विषयः अस्ति दर्शादियागः, यतोहि शिष्टैः आचर्यते। वेदबोधिता कर्तव्यताकमपि अस्ति, वेदेन बोधितकर्तव्यताकं दर्शादियागे अस्ति। तर्हि तत्र यत्र यत्र अलौकिक अविगीतशिष्टाचारविषयत्वं तत्र तत्र वेदबोधितकर्तव्यताकम् इति अत्र दृष्टान्ते साधितं। यथा पर्वतः वह्निमान् धूमात् इत्यत्र यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसम् इति वदामः, तद्वत् अत्र यत्र यत्र अलौकिक अविगीतशिष्टाचारविषयत्वं तत्र तत्र वेदबोधितकर्तव्यताकं यथा दर्शादिवत् इति एकम् उदाहरणम्, एकं दृष्टान्तं प्रदर्शितं। तर्हि इदानीम् अत्र दलसार्थक्यं वयं चिन्तनं कुर्मः। अत्र हेतौ अलौकिक अविगीतशिष्टाचारविषयत्वम् इति अस्ति। तर्हि अलौकिक इति पदमेव नास्ति इति चिन्तयतु। अविगीतशिष्टाचारविषयत्वम् इति एव वयं वदामः चेत् भोजनादौ व्यभिचारः भवति, भोजनादौ अतिव्याप्तिः भवति। केवलम् अविगीतशिष्टाचारविषयत्वम् इत्युक्ते भोजनादौ वेदबोधितकर्तव्यताकं नास्ति, यतोहि वेदः न वदति भोजनं कुर्यात् इति। भोजनं तत्र तत्र भोजनं करोतु इति वदति, परन्तु तत्र तात्पर्यं नास्ति यत् भोजनं भवान् कुर्यात् इति। किमर्थं वेदस्य आवश्यकता अस्ति भोजनं करोतु इति वदनार्थं? भोजनं करोतु इति वयं स्वयं कुर्मः, रागतः प्राप्तः अस्ति, तर्हि तत्र वेदस्य आवश्यकता नास्ति। तत्र लौकिकविषयः अस्ति तत्। अनन्तरम् अविगीतः अस्ति, निषिद्धः नास्ति, भोजनं न कुर्यात् इति कुत्रापि न दत्तं, निषिद्धः नास्ति, शिष्टैः क्रियते, शिष्टैः भोजनं स्वीक्रियते। तर्हि अत्र यदि अलौकिक इति पदं नास्ति हेतौ, तर्हि भोजनादौ अतिव्याप्तिः भवति। तर्हि इदानीम् अलौकिक इति वयं वदामः चेत् तदानीं भोजनं तु लौकिकमस्ति, रागतः प्राप्तः, तत्र वेदबोधितकर्तव्यताकं नास्ति। इदानीम् अलौकिक इति पदं वयं हेतौ स्थापयामः चेत् तदानीं भोजनादौ अतिव्याप्तिः न भवति। इदानीम् अविगीत इति पदं किमर्थं स्थापितम्? अलौकिकशिष्टाचारविषयत्वम् इति वदतु, तत् पर्याप्तं खलु। किमर्थम् अविगीत, निषिद्धं न भवेत् इति किमर्थं वदति इति चेत्, अविगीत इति पदं नास्ति चेत् तत्र रात्रिश्राद्धौ अतिव्याप्तिः भवति।
इत्युक्ते तत्र शिष्टैः केचन तत्र कैश्चित् शिष्टैः रात्रिश्राद्धं क्रियते, रात्रिश्राद्धं क्रियते, परन्तु वेदः वदति यद् रात्रिश्राद्धं न कुर्यात् इति वेदः वदति, परन्तु शिष्टैः तत्र क्रियते रात्रिश्राद्धः। तर्हि शिष्टाचारविषयत्वम् अस्ति रात्रिश्राद्धौ। रात्रिश्राद्धेन अलौकिकफलमेव प्राप्यते। तर्हि परन्तु रात्रिश्राद्धः निषिद्धः अस्ति, विगीतः अस्ति, विगीतः अस्ति, अविगीतः नास्ति। अतः अत्र हेतौ अविगीत इति पदं स्थापयामः चेत् रात्रिश्राद्धौ अतिव्याप्तिः न भवति। यतोहि रात्रिश्राद्धं विगीतः अस्ति, निषिद्धः अस्ति, वेदेन निषिद्धः अस्ति। अतः अत्र हेतौ अलौकिक अविगीत शिष्टाचारविषयत्वम् इति उक्तं। तर्हि अस्मिन् शिष्टपदं किमर्थं, शिष्टपदम् इति मास्तु, किमर्थं शिष्टपदम् इति किमर्थं वक्तव्यम्? अलौकिक अविगीत आचारविषयत्वम् इति वदतु खलु, किमर्थं शिष्टपदम् इति चेत् वस्तुतः शिष्टपदस्य आवश्यकता नास्ति। शिष्टपदं केवलं स्पष्टार्थं। शिष्टपदं नास्ति चेदपि कुत्रापि अतिव्याप्तिः न भवति। यथा अत्र शिष्टपदं नास्ति चेत् जलताडनादौ अतिव्याप्तिः भवति वा इति चेत् तथा नास्ति। यतोहि वेदेन एव उक्तमस्ति न कुर्यात् निष्फलं कर्म इति जलताडनादेः अपि निषिद्धत्वात्। तत्र हेतौ अविगीत इति पदम् उक्तम्। अविगीत इत्युक्ते यद् निषिद्धं नास्ति, तत्र जलताडनम् इत्युक्ते जले तत्र ताडनं यद् वयं कुर्मः तत्तु निषिद्धमस्ति, अविगीतं नास्ति, विगीतम् अस्ति। अतः तत्र तस्य वारणार्थं शिष्टपदस्य आवश्यकता नास्ति। अतः शिष्टपदं नास्ति चेदपि कुत्रापि अतिव्याप्तिः न भवति। अत्र शिष्टपदं केवलं स्पष्टार्थम् उक्तम् इति अत्र दत्तमस्ति। तर्हि अत्र अनुमानवाक्यं मङ्गलं वेदबोधितकर्तव्यताकम् अलौकिक अविगीतशिष्टाचारविषयत्वात् दशादिवत् इति कृत्वा तत्र मङ्गले वेदबोधितकर्तव्यताकम् अस्ति इति अनुमीयते। किमर्थम् इति चेत् अलौकिक अविगीतशिष्टाचारविषयत्वात्, यथा दर्शादिवत्। दर्शादिषु अलौकिक अविगीतशिष्टाचारविषयत्वं वर्तते, वेदबोधितकर्तव्यताकमपि वर्तते। यत्र यत्र हेतुः वर्तते तत्र तत्र साध्यं वर्तते इति कृत्वा अत्र अलौकिक अविगीतशिष्टाचारविषयत्वं मङ्गले वर्तते। मङ्गलं किमर्थं क्रियते इति चेत् समाप्तिसाधनार्थं, तत्र विघ्नाः न भवेयुः, विघ्ननिवारणार्थं तद् अलौकिकम् अस्ति। अविगीतम् इति निषिद्धं नास्ति, मङ्गलं निषिद्धं नास्ति कुत्रापि, शिष्टैः आचर्यते, शिष्टाचारविषयत्वमपि मङ्गले वर्तते इति कृत्वा वेदबोधितकर्तव्यताकं वर्तते इति अनुमीयते। अतः किं प्रमाणम् इति चेत् अनुमानप्रमाणेन मङ्गलं कर्तव्यम् इति अत्र साधितम्। भगिनी प्रश्नं पृच्छामि वा? अस्तु, तत्र जलताडनम् इत्युक्ते किम् अस्ति तत्र भगिनी? Just shaking your leg in the water. Oh, you sit on the bank and you just shake your legs. न कुर्यात् निष्फलं कर्म इति जलताडनं ताडनाद् इत्युक्ते निष्फलं वेदेन किम् इति चेत् किमपि क्रियते चेत् तत्र फलं भवेत्। तत्र किमर्थं क्रियते? एवमेव क्रियते, यु आर् फीलिङ्ग् बोर्ड् and you are doing it, right? अतः किमपि साधनीयम् इति कृत्वा जलताडनं न क्रियते। तर्हि दट् इस् नाट् शिष्टाचार, रैट्? शिष्टैः यत् आचरितं तदेव भवेत् किल? शिष्टैः न आचरितं तत् निष्फलमस्ति। तर्हि तत्र शिष्टपदं स्पष्टार्थं न कुर्यात् निष्फलं क्रियते दत्तमस्ति। शिष्टैः न क्रियते इति कुत्र दत्तमस्ति? शिष्टैः अपि प्रायः कुर्यात्, शिष्टैः क्रियेत, वयं न जानीमः कः करोति इति। परन्तु वेदेन साक्षात् उक्तमस्ति न कुर्यात् इति, वेदेन निषिद्धमस्ति, तत्र विगीतमस्ति। अतः शिष्टपदम् अत्र एतस्य निवारणार्थं क्रियते इति नास्ति। जलताडनस्य निषेधार्थं शिष्टपदं योजितम् इति नास्ति तत्र। ओके, अस्तु अस्तु। इत्युक्ते शिष्टपदं नास्ति चेदपि एतादृशकर्म न करणीयम् इति वेदेन उक्तम् इति निषिद्धमस्ति। शिष्टपदं नास्ति चेदपि इदं कर्म निषिद्धमस्ति। यदि अहं वदामि शिष्टपदम् अत्र स्थापयामि, यतोहि
शिष्टैः एतादृशकर्म न क्रियते इति कृत्वा अहं शिष्टपदं स्थापयामि इति वदामि चेत् अत्र वस्तुतः एतादृशकर्म तु प्रथम आदौ एव निषिद्धं वर्तते। अस्ति वा नास्ति वा एतद् निषिद्धं कर्म। शिष्टपदं स्थापनेन अस्य कर्मस्य निवारणं भवति इति न, अस्य कर्मणः निवारणं भवति इति न। अस्तु अस्तु अवगतं। न कुर्यात् निष्फलं कर्म जलताडनाच्छादनेः अपि निषिद्धत्वात् इति। अस्तु ओके ओके अस्तु भगिनि उत्तममस्ति। ओके तर्हि इदानीम् अहं किं चिन्तितवती इति कृत्वा अस्माकं बहु श्रमः अस्ति पठने प्रत्येकं स्वीकृत्य पठामः। अत्र न्यायबोधनीयमपि पठामः एकवारं, तेन सर्वम् एकवारमेव कुर्मः, अग्रे गच्छामः। तर्हि पुनः न्यायबोधनी पठनार्थम् अत्र आगन्तव्यमिति नास्ति, तदपि एकवारं पठामः। तर्हि तत्र एतावता तत्र मूलं पठितं, निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति मूलं पठितम्। अनन्तरं दीपिका अपि पठितं। दीपिका अपि अन्नभट्टेन लिखितं वा? अन्नभट्टेन दीपिका लिखिता। इदानीं न्यायबोधिनी इति गोवर्धनः इति कश्चन अस्ति, तेन लिखितमस्ति न्यायबोधिनी इति, तदपि एकवारं पठामः। न्यायबोधिनी अपि टीका वर्तते। तर्हि अत्र मङ्गलश्लोकः अस्ति, अखिलागमसञ्चारी श्रीकृष्णाख्यं परमं महः ध्यात्वा गोवर्धनसुधीः तनुते न्यायबोधिनीम् इति अस्ति। अखिलागमसञ्चारी, तर्हि अखिल आगमः इत्युक्ते तत्र लोके यद्यत् शास्त्रम् अस्ति तस्य सञ्चारी अस्ति श्रीकृष्णाख्यः, श्रीकृष्ण इति नाम्ना सः सर्वं जानाति, वेदेषु सः सञ्चरति, स परमं महः अस्ति, परमं ज्योतिः अस्ति सः। तं तादृशं ध्यात्वा अखिलागमसञ्चारी श्रीकृष्णाख्यं परममः, सर्वाणि अत्र नपुंसकलिङ्गपदानि, ध्यात्वा गोवर्धनसुधीः तनुते न्यायबोधिनीं। गोवर्धनसुधीः इति सुधीः अत्र गोवर्धनः इति अत्र यः ग्रन्थकारः अस्ति, न्यायबोधिनी इत्यस्य ग्रन्थकारः गोवर्धनसुधीः, गोवर्धनस्य पण्डितः, सः न्यायबोधिनीं तनुते इत्युक्ते करोति इत्यर्थः, न्यायबोधिनीं करोति। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् इष्टदेवता नमस्कारात्मकं मङ्गलं शिष्यशिक्षार्थं ग्रन्थादौ निबध्नाति निधाय इति। तर्हि अत्र निधाय इति अत्र दत्तमस्ति खलु, तत्र यथा दीपिकायाम् अस्माभिः पठितं तथैव अत्रापि अस्ति। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थम् इष्टदेवता नमस्कारात्मकं मङ्गलं, नमस्कारात्मकं मङ्गलं किमर्थं क्रियते? शिष्यशिक्षार्थं ग्रन्थादौ क्रियते, निबध्नाति इति सः अपि वदति। अत्र काठिन्यं नास्ति। आम् सम्यक् अस्ति। तर्हि इदानीं पुनः दीपिकां प्रति गच्छामः। ओके इत्युक्ते अत्र एतावता यद् उक्तं तत्र कोऽपि संशयः अस्ति वा? अत्र प्रतिपादयति वा, किम् अवगतमिति एकवारम् अग्रे गमनात् प्राक्? तत्र एकवारं दर्शयति वा भगिनि? तत्र दीपिकां दर्शयति वा? प्रयत्नं करिष्यामि। मन्दमेव गन्तुमिच्छामि। तत्र ननु मङ्गलस्य कर्तव्यत्वे किं प्रमाणमपि इति चेत् न इति प्रमाणम् इति चेत् न, बकारः इति चेत् न इति पूर्वस्मिन् श्लोके वा किं वदामि, श्लोके तत्र पूर्वपक्षी संशयः उद्धृतः अस्ति। तत्र किम् अस्ति इत्युक्ते किरातार्जुनीये अपि च तत्र किं तत् समाप्तम् इदानीं नूतन आक्षेपः। प्रमाणम् इति चेत् न, मङ्गलस्य कर्तव्ये किं प्रमाणम् इति चेत् न इत्युक्ते इत्युक्ते सः वदति मङ्गलस्य प्रमाणं नास्ति इति। ननु मङ्गलस्य कर्तव्यते किं प्रमाणम् इति प्रश्नार्थम् इत्युक्ते प्रमाणं नास्ति इति वदति सः।
पूर्वपक्षः किल तत् पूर्वपक्षः पूर्वपक्षी वदति मंगलस्य कर्तव्ये प्रमाणं नास्ति इति सः वदति, तर्हि सिद्धान्ती वदति न, तथा न, तथा न। शिष्टाचार अनुमित श्रुतिरेव प्रमाणत्वं। शिष्टाचारैः यत् अनुचारम् अनुचरन्ति ते तदेव प्रमाणमस्ति इति उक्तं। समाप्तिकामः मङ्गलाचरेत् इति आचर्यते तेन श्रुतौ अपि अस्ति इति अनुमीयते। हा, श्रुतेरपि प्रमाणत्वं। श्रुत्यामपि श्रुतौ अपि तत्र प्रमाणमस्ति इति कारणात् तत् स्वीकर्तव्यम् इति अस्ति। समाप्तिकामः मङ्गलाचरेत् इति श्रुतेः। समाप्ति यदा इच्छति कामः, समाप्तिकामः यः समाप्तिम् इच्छति तत् सः मङ्गलम् आचरेत् इति श्रुतेः वाक्यमस्ति। तथा हि मङ्गलं वेदबोधितकर्तव्यताकम् अलौकिक विगीतशिष्टाचारविषयत्वात् दर्शादिवत्। अत्र तु अनुमानम् इति प्रमाणमस्ति। दर्शादिवत् इति यागः अस्ति। दर्शादियागः तस्मिन् अलौकिक अवगीतशिष्टाचारविषयत्वम् अस्ति। इत्युक्ते लौकिकप्रयोजनं नास्ति यागेषु, तत्र अलौकिकप्रयोजनं भवति। अवगीत इत्युक्ते तत्र निषिद्ध, विगीत इत्युक्ते निषिद्धः अस्ति, अवगीतः इत्युक्ते निषिद्धः नास्ति। शिष्टाचारविषयत्वं यः शिष्टैः आचरति तदेव भवति इति उक्तं। वेदबोधितकर्तव्यताकं, वेदेन यत् उक्तं बोधितं तदेव कर्तव्यम् इति अपि अस्ति। तत्र साध्यम् अस्ति वेदबोधितकर्तव्यताकम् इति साध्यं। हेतुः अस्ति अलौकिकावगीतशिष्टाचारविषयत्वात् इति हेतुः अस्ति। कर्तव्यताकत्वं साध्यं क्षम्यतां। वेदबोधितकर्तव्यताकम् इति साध्यमस्ति। वेदबोधितकर्तव्यताकत्वं तत्त्वं, तदेव तत्र तत् दोषः। वेदबोधितकर्तव्यताकं ताकं नास्ति, कर्तव्यताकत्वं समीचीनं किल तत्र। तदेव साध्यमस्ति। हेतुः अस्ति अलौकिकविषय। वेदबोधितकर्तव्यताकत्वं मङ्गले साधनीयं। मङ्गले साधनीयं, सत्यं। मङ्गलम् इति तु तत्र साध्यं। हेतुः तृतीयं पक्षः। तत्र पक्षः मङ्गलम् अस्ति किल भगिनि, पक्षः मङ्गलम् अस्ति। मङ्गलं हेतुः तु अलौकिकविगीतशिष्टाचारविषयत्वम् इति हेतुः अस्ति। अलौकिक अवगीत, समीचीनं किल। अलौकिक अविगीत क्षम्यताम्। अलौकिक अविगीत शिष्टाचारविषयत्वम् इति हेतुः। उदाहरणमस्ति दर्शादियागः इति उदाहरणमस्ति। अतः तत्र अनुमानप्रमाणेन तत्र उक्तं तत्र मङ्गलं करणीयम् इति अस्ति। परन्तु तत्र भोजनादौ व्यभिचारका अलौकिक, तत्र किम् अस्ति, व्यभिचार अलौकिक इति। व्यभिचारवारणाय अलौकिक वारणाय, व्यभिचारवारणाय, अस्तु, व्यभिचारवारणाय अलौकिक इति। तत्र किं भोजनादौ व्यभिचार अलौकिक, अलौकिकशब्दः इति किमर्थं तत्र प्रयुक्तम् इत्युक्ते अलौकिक इत्युक्ते भोजनः आदिः ये कुर्वन्ति तत्तु लौकिकप्रयोजनमस्ति, तत्र तु अलौकिकप्रयोजनं नास्ति इति कारणात् अलौकिकशब्दः तत्र स्थापितः अस्ति। रात्रिश्राद् तत्र दोषः अस्ति किल भगिनि। रात्रिश्राद्धौ वारणाय अविगीत इति। अविगीतशब्दः किमर्थम् इत्युक्ते केचन शिष्टैः रात्रिश्राद्धं कुर्वन्ति, तत् निषिद्धमस्ति। अतः तत्र यत् निषिद्धमस्ति तत् न करणीयम्। अतः तत्र अविगीत इति शब्दः तत्र निक्षिप्तः अस्ति। शिष्टशब्दः किमर्थं कृतम् इत्युक्ते शिष्टशब्दं स्पष्टार्थमिति उक्तम् इति, स्पष्टार्थमिति उक्तं। तत्र किमर्थम् इत्युक्ते तत्र न कुर्यात् निष्फलं कर्म इति
जलताडनाद् जलताडनादेः अपि निषिद्धत्वात् इति। तत्र जलताडनम् इति तु निषिद्धकर्म अस्ति, केऽपि न कुर्वन्ति, यतोहि तत् निष्फलं कर्म अस्ति इति कारणात् तत्र शिष्टैः अपि तत् न कुर्वन्ति, तथापि तत् शिष्टशब्दः स्पष्टार्थमेव अस्ति इति अस्मिन् वाक्ये उक्तमस्ति। समीचीनं वा? सम्यक् अस्ति भगिनि, सम्यक् अस्ति, सम्यक्। अनन्तरं तत्र अन्यत्र किमस्ति, न्यायबोधिनी अपि अवगतं खलु, चिकीर्षितस्य ग्रन्थस्य? हा, तत्तु अवगतं। मङ्गलवाक्यम् अस्ति किल, तत्र यत् इच्छति तत् दर्शयति वा भगिनि एकवारं? तत्र मया दर्शितं न, तत् क्षम्यतां, तदेव उपरि अस्ति। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं इष्टदेवतान् नमस्कारात्मकं मङ्गलं इष्टदेवता मङ्गलं शिष्यशिष्यार्थं ग्रन्थादौ निबध्नन्ति निधाय इति। तत् चिकीर्षितस्य, चिकीर्ष इत्युक्ते किं वदामि, तत् सनन्तप्रयोगः अस्ति, वक्तुमिच्छा, वक्तुमिच्छा न कर्तुं न क्रुधातुकः, कर्तुमिच्छा यत् तस्य यस्य अस्ति तस्य ग्रन्थस्य यस्य कर्तुमिच्छा अस्ति न चिकीर्षितस्य ग्रन्थस्य इत्युक्ते ग्रन्थस्य एव तत्र कस्य विशेषणमस्ति भगिनि? कर्तुम् इच्छायाः ग्रन्थस्य विशेषणं किल? अस्तु, ग्रन्थः तत्र निर्विघ्नपरिसमाप्त्यर्थं किमर्थम् इत्युक्ते कथं प्रतिपादनीयम्? निर्विघ्नपरिसमाप्त्यर्थं विघ्नरहितं समाप्त्यर्थम्, अपि च इष्टदेवता नमस्कारात्मकम्, इष्टदेवता नमस्कारार्थं मङ्गलं क्रियते। किमर्थम् इत्युक्ते शिष्यार्थं, शिष्यस्य कृते शिक्षार्थं शिक्षार्थं, परन्तु तत् शिष्यस्य कृते शिक्षार्थं किल, तत्र भवति समासः भवति न भगिनि? शिष्यस्य कृते किमर्थं मङ्गलं चेत् शिष्यशिक्षार्थं, तत्र अहं मङ्गलं तत्र अहं मङ्गलं ग्रन्थात् बहिः अपि कर्तुं शक्नोमि खलु, किमर्थं ग्रन्थे एव स्थापनीयं मङ्गलम् इति चेत् सः ग्रन्थकारः करोति चेत् तर्हि तस्य शिष्याः ये सन्ति ते अपि पश्यन्ति, ओ मम गुरुः ग्रन्थे एवं कृतं, मङ्गलं कृतम् इति कृत्वा मया अपि कर्तव्यम् इति कृत्वा ते अपि अवगच्छन्ति, ओ मङ्गलं कर्तव्यम् आरम्भात् प्राक् इति ते अपि अवगच्छन्ति इति शिष्यशिक्षार्थम्। ओ अस्तु अस्तु, शिष्यार्थं ग्रन्थादौ शिक्षार्थं किं वदन्ति? शिष्यशिक्षार्थं न, किं वदन्ति अस्ति, दोषं वदन्ति अस्ति। शिष्यार्थमेव भवती वदति, शिक्षार्थं सत्यं, क्षम्यतां, शिक्षार्थं शिष्यशिक्षार्थं ग्रन्थादौ निबध्नाति निधाय इति तत्र स्थापितमस्ति इति तेन कः तत्र गोविन्दसुधीः इति उक्तम् इति मङ्गलं कृतम् इति न्यायबोधिन्याम् उक्तमस्ति। ओके भगिनि, अत्र स्थगनं कुर्मः, एकक्षणम् अहं रेकार्डिङ्ग् स्थगयामि।